तोटकाष्टकं विदिताखिलशास्त्रसुधा जलदे महितोपनिषत्सदितार्तनिधे हृदये कलये विमलं चरणं भव शङ्कर देशिकमे शरणम् करुणावरुणालय पालय मां भवसा गरदुःखविदून हृदम् रचयाखिलं। दर्शनतत्त्वविदम् भव शङ्कर शरणम् भवता जनता सुहिता भविता निजबोधविचारणचारुमते कलये भवशङ्करदेशिकमे भव शङ्करदेशिकमे शरणम् भव एव भवानिति मे नितरा समजायत चेतसि मम वारयमोह भव शङ्कर देशिकमे शरणम् सुकृतेऽधिकृते बहुधा भवतो भविता समदर्शनलालसता अतिथीनमिमम् परिपालय माम् भवशङ्कर शरणम् प्रगतिमवितुम् लिता कृतयो विचरन्ति महामः महा सच्चलतः